श्री परमात्मने नमः। अथाष्टमोऽध्यायः। अर्जुन उवाच, किं तद्ब्रह्म किं अध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्त मदिदेवं किमुच्यते अधियज्ञ कथं कोत्र देहेस्मिन् मधुसूदन प्रयाणकाले च कथं गेयोऽसि नियतात्मभिः। श्रीभगवानुवाच, अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्गः कर्मसंगितः अधिभूतं क्षरो भावः पुरुश्चाधिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृतां वर अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति स मद्भावं याति नश्चत्र संशयः यं व्यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवेति कौन्तेय सदा तद्भावभावितः। तस्मात् सर्वेषु कालेषु मामनुस्मरयुज्य च मय्यर्पितमनो बुद्धिर्मामेवेश्यस्य संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणमनुशासितार मणोरणीयां समनुस्मरेद्यः सर्वस्य धातारमचिन्त्यरूपा मादित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतां परं पुरुषमुपेति दिव्यां यदाक्षरं वेदविदो वदन्ते विशन्ति यद्यतयो वेतरागा यदिच्छन्तो ब्रह्मचर्यं चरन्ते तत्ते पदं संग्रहेण प्रवक्षे सर्वद्वाराणि संयम्य मनोहृदे निरुद्य च मूर्ध्न्याध्यायात्मन प्राण मास्थितो योगधारणाम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाते त्यजन् देहं स याते परमां गते अनन्यचेत्तः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गतः। आ ब्रह्म भुवनाल्लोकः
पुनरावर्तिनोर्जुन मामुपेत्य तु कौन्देय पुनर्जन्म न विद्यते सहस्रायुग पर्यन्त महर्यद् ब्रह्मणो विदुः रात्रिं योग सहस्रान्तां तेहो रात्र विदो जनः अव्यक्ताद्व्यक्तयः सर्वः प्रभवन्त्यः रागमे रात्रागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामः स एवायं भूत्वा भूत्वा प्रलीयते रात्रागमे वशः पार्थ प्रभवत्यः रागमे परस्तस्मातु भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यः स सर्वेषु भूतेषु नश्यत्सो न विनश्यते अव्यक्तोऽक्षर इत्युक्तस्तमाहुः परमां गते यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः स परः पार्थ भक्त्या लभ्यस्त्वनन्यया यशान्तःस्थानि भूतानि येन सर्वमिदं तथा यत्र काले त्वनावृत्ते मावृतिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायण तत्र प्रयाता गच्छन्ति ब्रह्म ब्रह्म विदो जनः धूमो रात्रिस्तथा कृष्ण षण्मासा दक्षिणायन तत्र चान्द्रमसं ज्योतिर्योगे प्राप्य निवर्तते शुक्लकृष्णे गतीयेते जगतः शाश्वते मते एकयायाच्च नावृत्ते मन्यया वर्तते पुनः नैते श्रिते पार्थ जानन् योगे मुह्यते कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपःसु चैव दानेषु यत्पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगे परं स्थानमुपैति चाद्य ॐ तत्सदिति श्रीमद्भगवद्गीतासु सुपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नामा